ओम श्रीमद्भागवतं तृतीयस्कन्धः। ओम नमो भगवते वासुदेवाय। तृतीयस्कन्धः प्रथमोऽध्यायः। श्रीशुक उवाच एवमेतत्पुरा पृष्टो मैत्रेयो भगवान् किल छत्रावनं प्रविष्टेन त्यक्त्वा स्वगृहमृद्धिमत्। यद्वा अयं मन्त्रकृद्वो भगवान् अखिलेश्वरः पौरवेन्द्रगृहं हित्वा प्रविवेशात्मसात्कृतं। राजोवाच कुत्र छत्प्रुर्भगवता मैत्रेयेणाससङ्गमः कदा वा सह संवाद एतद्वर्णयनः प्रभो। नयल्पार्थोदयस्तस्य विदुरस्यामलात्मनः तस्मिन् वरीयसी प्रश्नः साधुवादोपबृंहितः। सूत उवाच स एवं ऋषवर्योऽयं पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयताम् इति। श्रीशुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्णन् धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रावेश्य लाच्छा भवने ददाह। यदा सभायां कुरुदेवदेव्याः केशाभिमर्शं सुतकर्मगरिहं न वारयामास नृपः स्नुषायाः स्वास्त्रैर्हरन्त्याः कुचकुङ्कुमानि। द्यूते त्वधर्मेण जितस्य साधुः सत्यावलम्बस्य वनागतस्य न याचतोदात् समयेन दायं तमोजुषाणो यदजातशत्रुः। यदा च पार्थ प्रहितः सभायां जगद्गुरुर्यानि जगाद कृष्णः न तानि पुंसाममृतायनानि राजोरुमेने क्षतपुण्यलेशः। यदोपहूतो भवनं प्रविष्टो मन्त्राय पृष्टः किल पूर्वजेन अथाह तन्मन्त्रदृशां वरीयान् यन्मन्त्रिणो वैदुरिकं वदन्ति। अजातशत्रुः प्रत्यक्षदायं तितिक्षतो दुर्विषहं तवागः सहानुजो यत्र ब्रकोदराहि स्वसन्रुषाय त्वमलं बिभेषि। पार्थास्तु देवो भगवान् मुकुन्दो गृहीतवान् सच्छितिदेवदेवः आस्ते स्वपुर्यां यदुदेवदेवो विनिर्जितासे सनदेवदेवः। स एष दोषः पुरुषद्विडास्ते ग्रहान् प्रविष्टो यमपत्यमत्या पुष्णासि कृष्णाद्विमुखो गतश्रीः त्यजा स्वशैवं कुलकौशलाय।
इत्युच्यवांस्तत्र सुयोधनेन प्रवृद्धकोपस्फुरिताधरेण असत्कृतसत्स्पृहणीयशीलः छत्ता सकर्णानुजसौबलेन क एनमत्रोपजुहाव जिह्मं दास्याः सुतं यद्बलिनैव पुष्टः तस्मिन् प्रतीपः परकृत्य आस्ते निर्वास्यतामासु पुराश्वसानः स एत्थमत्युल्बळकर्णवाळैः भ्रातुः पुरोमर्मसुताडितोऽपि स्वयं धनुर्द्वारि निधाय मायां गतव्यथोया दुर्मानयानः स निर्गतः कौरवप्रणलब्धो गजाव्ययात्तीर्थपदः पदानि अन्वाक्रमत्पुण्यचिकीर्षयोर्व्यां स्वधिष्ठितो यानि सहस्रमूर्तिः पुरे सुपुण्यो पवनाद्रिकुञ्जे स्वपङ्कतोये सुसरेत्सरःसु अनन्तलिङ्गैः समलङ्कृतेषु चचार तीर्थायतने स्वनन्यः गाम्पर्यटन्मेध्य विविक्तवृत्तिः सदा प्लुतोदः शयनोऽवधूतः अलक्षितः स्वैरवधूतवेषो व्रतानि चेरे हरितोषणानि इत्थं व्रजन् भारतमेव वर्षं कालेन यावद् गतवान् प्रभाषं तावच्छशास क्षितिमेकचक्राम् एकातपत्रा मजितेन पार्थः तत्राथ शुश्रावसुहद्विनष्टिं वनं यथा वेणुजवह्नि संश्रयं संस्पर्धया दग्धमथानुशोचन् सरस्वतीं प्रत्यज्ञाय तूष्णीम् तस्यां तृतस्यो सनसो मनोश्च प्रथोरथाग्ने रसितस्य वायुः तीर्थं सुदासस्य गवां गुहस्य यश्राद्धदेवस्य स आशिषेवे अन्यानि चेह द्विजदेवदेवैः कृतानि नानायतनानि विष्णोः प्रत्यङ्मुख्याङ्कितमन्दिराणि यद्दर्शनात् कृष्णमनुस्मरन्ति ततस्त्वतिव्रजसुराष्टमृद्धं सौवीरमत्स्यान् कुरुजाङ्गलाश्च कालेन तावद्यमुनापुमेत्पेत्य तत्रोद्धवं भागवतं ददर्श
स वासुदेवानुचरं प्रशान्तं बृहस्पतेः प्राक्तनयं प्रतीतम् आलिङ्ग्य गाढं प्रलयेन भद्रं स्वानाम पृच्छद् भगवत्प्रजानाम् कच्चित् पुराणौ पुरुषौ स्वनाभ्य पाद्म्यानुवृत्तेः किलावतीर्णौ आशात उर्व्या कुशलं विधाय कृतक्षणौ कुशलं सूरगेः कच्चित् कुरूणां परमः सुहन्नो भामस आस्ते सुखमङ्गसौरिः यो वै स्वशरणां पितृवद् ददाति वरान् वदान्यो वरतर्पणेन कच्चिद्बरूथाधिपतिर्यदूनां प्रद्युम्न आस्ते सुखमङ्गवीरः यं रुक्मिणी भगवतोऽभिलेभे आराध्य विप्रान् स्मरमादिसर्गे कच्चित् सुखं सात्वत वृष्णे भोज दासार्हकाणाम् अधिपः स आस्ते यमभ्यसिञ्चच्छतपत्रनेत्रो नृपासनाशां परिहृत्य दूरात् कच्चिद्धरे सौम्यसुतः सदृच्छ आस्ते गृणीरथिनां साधुशाम्बः असूतयं जाम्बवती व्रताढ्या देवं गुहं योऽम्बिकया धृतोऽग्रे क्षेमं स कच्चिद् युयुधान आस्ते य फाल्गुनालब्धधनुरहस्यः लेभेञ्जसाधो छजसेवयैव गतिं तदीयां यतिभिर्दुरापाम् कच्चिद्बुधः स्वस्त्यनमीव आस्ते स्वफल्कपुत्रो भगवत्प्रपन्नः यः कृष्णपादाङ्कितमार्गपांसु स्वचेष्टत प्रेम विभिन्न धैर्यः कच्चित् शिवं देवकभोजपुत्र्यः विष्णु प्रजाया इव देवमातुः या वै स्वगर्भेण दधार देवं त्रयी यथा यज्ञवितानमर्थम् अपेस्विदास्ते भगवान् सुखं वो यः सात्वतां कामदुघो निरुद्धः यमामनन्ति स्मः शब्दयोनिं मनोमयं सत्त्वतुरीयतत्त्वं श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव अपि स्विदन्ये च निजात्मदैव अनन्यवृत्त्या समनुव्रताये हृदीकसत्यात्मज चारुदेष्ण गदादयः स्वस्ति चरन्ति सौम्य
अपि स्वदोर्भ्यां विजयाच्युताभ्यां धर्मेण धर्मः परिपाति सेतुं दुर्योधनोतप्यतयत्सभायां साम्राज्यलक्ष्म्या विजयानुवृत्त्या। किं वा कृताघे स्वघमत्यमर्षि भीमो हि वह्निर्घतमं व्यमुञ्चत् यस्याङ्घ्रिपातं रणभूर्नसेहे मार्गं गदायाश्चरतो विचित्रम्। कच्चिद्यशोधा रतयूथपानां गाण्डीवधन्वो परतारितारास्ते अलक्षितो यच्छरकूटगूढो मायाकिरातो गिरिशस्तुतोषः यमावुतस्वेत्तनयौ प्रथायां पार्थैर्व्रतौ पक्ष्मभिरक्षिणीव रेमात उद्दाय मृधेश्वरिक्थं परात् सुपर्णा विववज्रवक्त्रात्। अहो प्रथापि ध्रियतेर्वकार्थे राजर्षिवर्येण विनापि तेन यस्त्वेकवीरो धीरथो विजिज्ञे धनुर्द्वितीयः ककुभश्चतस्रः। सौम्यानुशोचे तमदः पतन्तं भ्रात्रे परेताय विदुद्रुहेयः निर्यापितो येन सुहृत्स्वपुर्या अहं स्वपुत्रान् समनुव्रतेन। सोऽहं हरिर्मर्त्यविडम्बनेन दृशो नृणां चालयतो विधातुः नान्योपलक्ष्य पदवीं प्रसादात् चरामि पश्यन् गतविस्मयोऽत्र। नूनं नृपाणां त्रिमदोत्पथानां महीं मुहुश्चालयतां च मूभिः वधात् प्रपन्नार्तिजिहीर्षयेषो प्युपैच्छताघं भगवान् कुरूणाम्। अजस्य जन्मोत्पथनासनाय कर्मण्यकर्तुर्ग्रहणाय पुंसां नन्वन्यथा कोर्हति देहयोगं परो गुणानामुतकर्मतन्त्रम्। तस्य प्रपन्नाखिललोकपानाम् अवस्थितानामनुशासने स्वे अर्थाय जातस्य यदुस्वजस्य वार्तां सखे कीर्तयतीर्थकीर्तेः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विदुरोद्धव संवादे प्रथमोत्सवः श्रीकृष्णार्पणम् अस्तु। ओम नमो भगवते वासुदेवाय।
हरि ओम तत्सत। श्री परमात्मने नमः।